आशीर्वाद घणम्। शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति। शतमानं भवति शतमानकं शतमानं भवति शतायुः शतायुर्भवति शतमानकं शतमानं भवति शतायुः। शतमानमिति शतमानं भवति शतायुः शतायुर्भवति शतायुः पुरुषः पुरुषः शतायुर्भवति शतायुः पुरुषः शतायुः पुरुषः पुरुषः शतायुः शतायुः पुरुषः शतेन्द्रियः शतेन्द्रियः पुरुषः शतायुः शतायुः पुरुषः शतेन्द्रियः शतायुरिति शत आयुः पुरुषः शतेन्द्रियः शतेन्द्रियः पुरुषः पुरुषः शतेन्द्रिय आयुष्यायुषि शतेन्द्रियः।